रत्नमये सुवर्णचषकेर्भृङ्गैरमद्भिर्युतो सानन्दं सुरसुन्दरीभिरभिदो हस्तैस्तु तन्ते मया केशेषु भ्रमरप्रभेषु सकलेष्वङ्गेषु चालिप्यते श्रीविद्याम्बायै नमः गणो समर्पयामि मातः कुङ्कुमपङ्कनिर्मितमिदं देहे तवोद्वर्तनम् सत्याहं कलयामि हेमरजसा सम्मिश्रितैर्केसरैः केशानामलकैर्विशोच्य विमलैः कस्तूरिकाद्यान्वितैः आनन्दे नवरत्नकुम्भनिहितैः सम्वासितोष्णोदकैः श्रीविद्याम्बायै नमः वर्तनं समर्पयामि प्रतिदुग्धकृते समाक्षिके सितया शर्करया समन्वितैः कृपया सरस्वती सरस्वत्यभिनो शिवस्यो मापस्परेः पयसा वान आधक यशस्वनः सख्या वेश्याः नमात्वच्छेत्रान्यरणानि गन्मा ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा